श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं
वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी
मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं
हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमानरक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमानन्दनम् उददादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मरुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उदद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये।